दशमः सर्गः मंदोदरी दर्शनम्। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् दान्तकाञ्चन चित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हास्तरणोपेतैर् उपपन्नं महादनैः जातरूपपरिक्षिप्तं चित्रभानु समप्रभम् अशोकमाला विततं ददर्श परमासनम् तस्य चैकतमे देशे सौग्र्यमाला विभूषितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम् वालव्यजनहस्ताभिर्वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितम् परमास्तरणास्तीर्णम् आविकाजिनसंवृतम् धामभिर्वरमाल्यानां समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससम् लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं स तडिद्गणं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं स वृक्षवनगुल्माढ्यं प्रसुप्तम् इव मन्दरम् क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोऽपासर्पत् सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् गन्धहस्तिनी संवृष्टे यथा प्रश्रवणं महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनां सौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातां सौ सङ्गतौ बलसंयुतौ सुलक्षण नखाङ्गुष्टौ स्वङ्गुलीतल लक्षितौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्षतज कल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगन्धर्वदेवदानवराविनौ ददर्श स कपिस्तस्य बाहुशयन संस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां सबरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे अचलसङ्काशः शृङ्गाभ्यामिव मन्दरः च्यूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः दृष्टान्नरसं संयुक्तः पानगन्धपुरःसरः तस्य राक्षसराजस्य निशश्चक्राम महामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तथाहारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणापविद्येन क्षौमेन क्षतजेक्षणं महार्हेण सुसंवीतं पीतेनोत्तमवाससा माशराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तम् इव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैर्दीप्यमाना चतुर्दिशं प्रकाशीकृतं सर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चान्या ददर्शसु
महात्मनः पत्नी स प्रियभार्यस्य तस्य रक्ष पतेर्गृहे शशिप्रकाश वदनाश्चारुकुण्डलभूषिताः अम्लानमाल्याभरणादश हरियूतपः वृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णां ददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददश तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुके नासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पदहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परेष्वज्येव कामिनी काचिद्वंशं परेष्वज्य सुप्ता कमललोचनारः प्रियतमं लब्ध्वा सकाममिव कामिनी विपञ्चीं परिगृह्यान्यानियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशे ऋतुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्तेन कक्षगेन कृशोदरी पणवेन सहानिन्द्या सुप्त्या मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैव सक्तडिण्डिमां प्रसुप्ता तरुणं वत्समुपगृह्येव भामिनी काचिदाडम्बरं नारी भुजसम्भोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालैव परिमार्जिता पानेभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्य शुश्रूणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परेष्वज्या परास्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्या कामुकानिव तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नामपरां स कपिस्त्रियम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम्।